बर्फ गलेगी फिर से, फसलें पकेंगी, मेरी दुआ चले दुआ। टुकड़ा हूँ तेरे दिल का, एक बार फिर। देखो, हाथ पकड़ो, हाथ, हाथ पकड़ो। तेरी बिजली का जो बिल है आज से मेरा, तो मैं सूरज को झटक दूंगा, तो मैं सावन को गटक लूंगा, तो जो लफ्ज़ों में नहीं मेरा सामने देखो, सामने। दिल पे चले ना कोई जोर। सामने देखिए, सामने। चले नहीं, मैं तेरे पीछे पीछे चलूं, तेरे बिन यारा कितने तक जाने। ओ तेरे संग यारा, खुश रंग बहारा, तू रात दीवानी, मैं ज़र्द सितारा, इशारा। जावे नूर है सोना सा एक आसमां, तेरे संग यारा, खुश रंग बहारा। थोड़ा आवाज कम है। मैं तो तेरे जो तू ओ भाभी, ओ भाभी। ए छोटू। ये कल्पना, अरे गॉसिप बाद में करना। तेरे नाम से जीने की, तेरे नाम से। ऐसे दिखाओ, ऐसे घुमाओ, घुमाओ हाथ। खड़े होइए आप लोग। ले लो ले लो ले लो। बंद किया भाई, सामने देखो। खाना खा लो तो फिर पकड़ती हूँ। सामने देखिए। थोड़ा हंसो। नहीं नहीं, सामने देखिए। जा तू। हाँ क्या बात? मास्क लगा। टाइम मिल रहा है 15 मिनट है। चलो भाई, हाथ लगाइए, खड़े होइए, हाथ लगाइए, इसको हाथ लगाइए, सामने देखो, सब लोग सामने देखिए, सामने। जाओ एक जन उधर देखो। कौन भंडारा आप भी गलत बात कर रहे हो। हेलो, आज शर्मा का कोई किया होगा मुझे शर्मा ना शर्मा किया तो तुम शर्मा Bye. ओम अस्य प्राणापतिशब्द अस्य प्राणारक्षिता देवता। ओम मंगलम भगवान ऐसे ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलाय तनो हरिः। ओम सर्वमंगल जोड़ो ऐसे, ऐसा हाथ जोड़ो सामने देखो। ओम श्रीमन्महागणाधिपतये नमः। स्वस्ति नो बृहस्पतिर्दधातु त्रिकदन्वामरुता वृष्णिमातरः शुभं जवानो विगते सुयज्ञमयः अग्निर्दिवामनवः सूर्यचक्षसो विश्वेनो देवा अवसागमन्निह भद्रं करेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः पितरो भवन्ति मानो मर्यारीर्गितार्गन्त अदितिर्दोरदितिरन्तरिक्षमदितिर्माता सविता विश्वे देवा अदिति पञ्चजना अदितिर्यातमदितिर्जनित्वं शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिराप शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे सन्न कुरु प्रजाभ्यो अभिन्न पशुभ्य विश्वानि देव शान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः उमामिश्राभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः सर्वे भूदेव वासुदेवताभ्यो देव्यो सर्भ्यो विद्युत्ब्राह्मणेभ्यो नमः। श्रीदुःसहिताय श्रीमन्महागणाधिपतये नमः। सस्वर्णं चित्रभुजं प्रसन्नवदनं ध्यायत सर्वविघ्नोपशान्तये अभीप्सितार्थ सुरासुरैः सर्वविघ्नः हरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके विद्याबलं दैवबलं तदैव लक्ष्मीपते ते शुभं स्मरामि। लाभस्ते शान्तिस्ते शान्तिस्ते पराजय तेषां जागरणा यत्र योगेश्वरः कृष्णो यद्वासो हरोहरा तस्ते विद्योगो देवागे देवतेत्वा सन्न्यासन्ते अन्तो मां वीरापतिपालते देशानित्याभियुक्तानां योगक्षेममाम्यहम्। अस्मितं सकल कल्याणं भाजनं यत् जायते पुरुषं तमजं नित्यं भजामि सर्वाणि च वन्दे काचित् कामं भवानी मनघानि वक्तुण्डः महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सरस्वती प्रणम्यादं सङ्कल्पः। कर्णें सुवर्णरत्नत्रयां चन्द्रावरणमयं लक्ष्मीं जातवेदो मया वः। ओम श्री कृष्णाम्बिकाभ्यां नमः। कुबेराय नमः। महालक्ष्मी नमः। सर्वाङ्गेषु स्नानीयं जलं समर्पयामि। ओम बरुखये वेदगं सर्वं दधूतं दशमाभ्यं माउतां तत्त्वसानो यदन्येनातिरोहते एतावानश महिमातो जाया च मूर्खा पादोष विश्वाभूतानि विवादस्यामृतं दिवे त्रिपादो दौदन्मूर्खा पादोषेया भवत्पुनः ततो विसर्गकामपाशनामसने अभिमि। ओम दिवासुवासाः परवेदाघातो श्रेयान् भवति जायमानः तं देराचः कवर्यन्ते स्वाध्यो मनसा देवयन्तः वस्त्रोपस्त्रं रक्तसुस्तं समर्पयामि। ओम त्वाङ्गधर्वाकरस्त्वां धृत्वा बृहस्पतेः त्वामोखदेशोभो। ओम विवासवासा वस्त्रान्तात्मनियं जलं सेवानां दुर्मोह्यं प्रतिगृह्यताम्। वनस्पति रसोद्भूतो गन्धाद्यो गन्धोत्तमः आग्रह देवानां धूपो ह्यं प्रसीदेतां दीपकं दर्शयामि। ॐ चन्द्रमा मनसोचास्तसचोः जायत श्रोत्राद्वायुक्तान् वरिणाजोजितं मया दीपं गृहान्वेषा त्रैलोक्यादिविलापहं दीपकं दर्शयामि। हस्तो प्रक्षाल्य नैवेद्यं पुरतः संस्थाप्य। ॐ अन्नमदे। अरे कहीं ओम माधवाय नमः। ओम नारायणाय नमः। हस्त प्रक्षाल ओम ऋषिकेशाय नमः। पुंडरीकाक्ष पुनः पुंडरीकाक्ष पुनः। ओम अपने बहिनी के ब्यूटी पार्लर में ले जा सनम। मंडप में आएगी। गिराय दे। पकड़ गिरा दे। दुर्वा खाली किती ह्याच्या नाव। दुर्गा क्षमा शिवा धात्री स्वाहा सदा नमस्तुते। जय देवी कालरात्रि नमस्तुते। वागर्था इव संपृक्त वागर्था प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरं। तदेव लगनं सुदिनं तदेव विद्याबलं तदेव बलं तदेव लक्ष्मीपते ते जगन्स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः। ये देखिए मंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। भैया किस लगाओ चलो और भाई अच्छे छोड़ के सफला संतु पूर्णा संतु मनोथा सत्रुणा बुद्धिना सुस्तु मित्रा। ये भैया हाँ भैया लड़की को उठाई जल्दी, लड़की लाइए, लड़की को उठाई। गुरुजी कहाँ गए? हिसाब करें, हिसाब करके। हाँ दे दे भैया। दे दे भैया। इधर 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 इधर। हावर हावर गुरुजी। हाँ ये साइड ये मके रखे रही ने। ये तो कम बेची तो नहीं बात है पंडित। पंडित तू है, हम बताए तो कैसे चाहिए बात। कहा गया कि साधु भवाना सर। ओम प्रभजानां मदः सुरजवेनावः प्रभुर्या उपमा असविषाः ततस्य निव सतस्य विवः। ॐ विष्णोर्विचक्रमे त्रेधा निदधे परं तमूरमस्य पागुं सुरे स्वाहा। नमस्ते रुद्रमन्यवहुतो दैखवे नमः बाहुभ्यां मुद्दते नमः। ओम यज्ञोपवीतं परमं पवित्रं प्रजापते स्वजं पुरस्ताताय सुमग्नं यज्ञोपवीतं परमं। अरे उन लड़की तो भाई डालेगा। सीधा हाथ रखो। ओम समन्दन्तो विश्वे देवाः समापोर्यान्नं स मातरिश्वा संधाता समुद्रस्थिरधातुः। मोहित को पकड़ा। दादा का नाम शृङ्गारलम्बोदरः सिन्दूरार्चितदिग्गजेन्द्रवदनः पादोरणन्नूपुरः। पंडित जी ओम यं ब्रह्मा वरुणेन्द्र समर्तस्त्वं वेदैः साङ्गपदक्रमोपनिषदैर्गायन्त्यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः। अस्यां रात्रौ अस्मिन् मङ्गलमण्डपाभ्यन्तरे श्रीमन्नन्दनन्दन चरणकमलभक्तियन्राज धर्ममूर्ति धर्मावतार समर्पता सभासिंहासनदत्ता विराजेतां भक्तैश्चक्रगदाशिखां गुणं तर्जिनं विभ्राणामनुलाथितां वत्सरां गुणां त्रिनेत्रां भजे। धर्ममूर्ति धर्मावतार श्री समर्पता मातां अरे जा ले जा रहे हैं उधर। गौतम अरे बढ़िया जा बैठो, ले जा रहे हैं, चलो बैठो, ले जा रहे हैं, बैठो। लालचंद तरमड़ ऐसे मैं पहुंचवा दिया भैया तुम। तरमड़ एम नित्यं महेशं रजतगिरिनिभं चारुचन्तावसङ्घं रत्नाकल्पोज्ज्वलाङ्गं परशुपराधीत्यस्तं प्रसन्नं पद्मासीनं समन्तात्तसुमर्गणे व्यासकृतिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। अस्यां रात्रौ वसुन्धरे स्वस्तिमन्नं। गोत्र अपना गोत्र नाम ले भारद्वाज, क्या गोत्र है? गौतम गोत्र, अपना नाम ले लीजिए। कल्पना अपन नाम ले लीजिए। हाथ जोड़ा, लड़की प्रार्थना करो। ओम कन्या कनक संपन्नाम कन्याभरण युताम दास्याम। आप इधर से हाथ लगाओ, इधर से यार हाँ। सोपूर्ण सकलशास्त्राश्रुत फल प्राप्ति कामः गोत्रः। ओम भारद्वाज गोत्र। ओम शुक्ल यजुर्वाद माध्यम साक्षाध्यायिनः भारद्वाज गोत्रः हरिनाथ नाम्नः पौत्रायां शुक्ल यजुर्वाद माध्यम साक्षाध्यायिनः सतेव भारद्वाज गोत्रस्य नारायण नाम्नः पौत्रायां शुक्ल यजुर्वेद माध्यम साक्षाध्यायिनः रामजी नाम्नः पौत्रायां। ओम शुक्ल यजुर्वेदान्तर्गतां वासमाध्यम साक्षाध्यायिनः वरापौत्र्यम्। ओम कश्यप गौतम गोत्र्यम् यशवंत शर्मा नाम्नः पुत्र्यम्। ओम प्रविता महादेनां कन्या वरकन्यावरत्रयम्। ओम अद्य पौत्र्यं लालचन्द पौत्र्यं यशवंत शर्मा नाम्नः पुत्र्यम्। ओम अमुकी नामने कन्यां, कन्या क्या नाम है बोलिए? तुभ्यम अहम संप्रददे। वो कलैया इनके हथों पलटी मार दो, लोहिया पलटी मार, सब जल गिरा दो भैया, सब जल छोड़ दो। हाँ बहुत सुंदर जल गिरा है, हाँ बहुत अच्छा लगता है। हाथ मिला लो, आप जाके जब कहो तो मैं हाथ मिला, जैसे मिलाइए तो हो, हाँ ऐसे, हाँ एक ही हाथ मिला। जब मौका गृहणीयात बोलिए, गृहणीयात मैंने आपको ग्रहण किया, ठीक है। स्वस्ति ब्रूयातम, चलिए। अर्थे च कामे च त्वयं नातिचर्तव्या, कहो नातिचरम। कोदात कस्मा आदात कामो दात कामा यादात कामो दाता कामाफलतम कामै दत्ते। कहो यस्त्वया धर्म चर्तव्यः सो अनयासः धर्मे च अर्थे च कामे च त्वयं नातिचर्तव्या, कहो नातिचरा। कोदात कस्मा आदात कामो दात कामाया दात कामो दाता कामफलतम कामै दत्ते। कह यस्त्वया धर्म चरितव्यः सो ओके खोल दे, खोलो। ये आपको खुलवाइए, पर ये खुलवाइए। इतना ही बारी पारा। ओम विराजो दो विराजो। हाँ सीधा करो कर भैया, भैया हाथ ऐसे कहिए कि सीधा करिए, या हाँ। कन्या सर्वमंगल मांगल्ये शिवे सर्वासाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। स्थले कौस्तुभं मासाग्रे वरम, आगे आगे। वेणुकरे कंकणं सर्वांगे हरिचन्दनं सुललितं कंठे च मुक्तावली गोपाल परिवेष्टितो विजयते गोपाल चूड़ामणि। आओ आओ आप ओम विराजो मसीमय पाध्याये विराजो दोह। लड़की ओम सर्वमंगल मांगल्ये शिवे सर्वासाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। अक्षता पांतु लड़किया की मस्तके ललाटे टीके। काजे लगाई दे किसी को हाथ नहीं लगाए। हम डाल सकते हैं, हम डाल सकते हैं। कन्यादान संपूर्ण फल प्राप्त्यर्थम। उषा उनके लिए पंडित जी। हाँ भैया आपके बात है। हाँ ओम विराजो दो होश है। माथे लगाया जाए। रोज माथे ऐसे। ओम विराजो दोह विराजो दोह मसीमय पाध्याये विराजो दोह। दो बार लड़की। सर्वमंगल मांगल्ये शिवे सर्वासाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। ओम आदित्यावसो रुद्रा विश्वेदेवा मुद्रा तिलकं प्रेक्षन्तु धर्मकामाः सिद्धये। एक जने पहले लड़कियां के तीन बार माथे लगाया जा। न्यूबेरी लड़की पे। ओम सर्वमंगल मांगल्ये शिवे सर्वासाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। कल अक्षत छोड़ो अक्षता पांतु तुम चले क्या लगाओ क्या के लड़की। ओम आदित्यावसो रुद्रा विश्वेदेवा मुद्रा तिलकं प्रेक्षन्तु धर्मकामाः सिद्धये। कन्यादान समय दत्तं सिद्ध्यर्थं अनुकूल राय अमित नामने पात्राय तुभ्यम हम संप्रति। हे पण यहाँ से। हाँ हाँ, हे पण यहाँ पहिले। चला। सब एक है। ओम विराजो दो होश विराजो दो मुसी में पात्याय विराजो दो। सर्वमंगल मांगल्ये शिवे सर्वासाधिके शरणे त्र्यंबके गौरी नारायणी नमस्तुते। अक्षता पांतु। जो जैसा नियम। ओम विराजो दोष विराजो दो मसी में खाली पहले लड़कियां का 3 बार लड़कियां के 2 बार लड़की। ओम विराजो दोष विराजो दो मसी में पाते विराजो दो। सर्व मंगल मांगल्ये शिवे सर्वासाधिके शरणे त्र्यंबके 2 बार लड़की का। नारायणी नमस्तुते। पैर छोड़ा। हाँ, लड़कियों के पे छोड़ा हमें क्या कहूँ कि ना है का। कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं साग्रे वरमौक्तिकं करतले वेणुकणे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावले गोमान्यै परिवेष्टितो विजयते गोपालच्युतामणि। ओम विराजो दो होश विराजो दो मुसी में पात्याय विराजो दो। सर्वमंगल मांगल्ये शिवे सर्वासाधिके शरणे त्र्यंबके गौरी नारायणि नमोस्तुते। अक्षता पांतु। क्या चीज लगा हुआ? क्या चीज? कन्यादान समय माथे लगाओ, माथे लगाओ। हाँ, धो धो, पहले धो धो के माथे लगाओ। हाँ, माथे लगाओ। ओम विराजो दोष विराजो दो ओम विराजो दो विराजो दो विराजो नमस्तुते। नारायण। अक्षता पांतु। हाँ, वर्णम के होम पहले वर्ण ए मिश्रा जी। आओ बैठे। ब्राह्मण नहीं वरण नहीं हो कन्या ग्रहण जो गोदान कन्या भारद्वाज गोत्र क्या नाम अमित कही शर्मा कन्या ग्रहण दोष निवृत्त्यर्थं शुभ फल प्राप्त्यर्थं इदं गो निष्कैभूतं द्रव्यं दुग्धपान निमित्तिक द्रव्यं चंद्रदेवतं। फ्री है भैया? हाँ, फ्री हो गया। आगे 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 कब? हाँ, लड़की पक्ष वाले खाली होंगे। सूर्याय नमः। ओम सदसे रखा पुरुषा सहस्राक्षा सहस्रपादां सभूमिगुं सर्वतत्त्वगुणं स्वाहा। पुरुष एवेदगुं सर्वं भूतं स्वाबिम्बं उदां स्वाहा। ओम एतावांश महिमातो जायात पुरुषा पादो सुमित्वा भूतां सुपदं दिवे स्वाहा। विवादोदत्रुकापादोषयः ततो विकं गिरं शासनाशने स्वाहा ततो विराट जातिराजोतिपूर्वः स्वजातो अत्यरजमृतः उरु तदस्य दोदपद्वांसं शुद्रो जायत स्वाहा चंद्रमा मनसो जायत प्राणस्य मुखादग्निर्जायत स्वाहा नाभ्याशितन्तर्गुंसिष्णोभ्यां भूपृता श्रोत्राधा लोकान् कल्पयन्न स्वाहा जद्रेर्वजनदेवासान्तरं स्वाहा ॐ चित्तं च स्वाहा इदमाकुत्यै नमः ॐ विज्ञातं च स्वाहा इदं विज्ञाताय नमः ॐ ज्ञातिस्य स्वाहा इदं विज्ञात्यै नमः ॐ मनस्य स्वाहा इदं मनुष्ये नमः ॐ शक्वरस्य स्वाहा इदं शौकर्भ्यो नमः ॐ दर्शस्य स्वाहा इदं दर्शाय नमः ॐ पौर्णमासं च स्वाहा इदं पौर्णमासाय नमः ॐ बृहत् स्वाहा इदं बृहते नमः ॐ रथन्तरं च स्वाहा इदं रथन्तराय नमः स्वाहा रजं रामं जनन्तु देवा वेदब्रह्मस्मै ब्राह्मणविदं स्वाहा स्वाहा प्रवेमिमानं निरिशो मोदवीर्यं स्वाहा बिना देखे इदं पृथिवे नमः। स्वाहा ऐसे कर थोड़ा देखो। हाँ बस ऐसे ऐसे बस ठीक है ऐसे ऐसे बस ऐसे ऐसे ये आप दिया जाए भैया। ओम एयं नार्यो राजानाव कंतिका आयुष्मानस्तु मे पतिरेधन्तां ज्ञातु मम स्वाहा इदम् अग्नये नमः। ॐ इमां राजानाव पम्यग्नौ समृद्धिकरणं तव मम तुभ्यं शोनं तग्निवेगुं स्वाहा इदम् अग्नये नमः। जगतः पितरौ वन्दे पार्वती परमेश्वरौ। आके अपने अपने स्थान में खड़े हो जाओ। अब तू फिर वही पीढ़ा खड़ा हो जा फिर उसे चलो मुञ्चते मापते स्वाहा इदम् अर्यमणे नमः। ॐ इदं नार्यपते राजानापन्ता आयुष्मानस्तु मे पतिरत्नं ज्ञातुं स्वाहा इदम् अग्नये नमः। ॐ इमां राजानावपम्यग्नौ समृद्धिकरणं तव मम तुभ्यं सर्वं स्वाहा इदम् अग्नये नमः। फिर चलो चलो फिर नीचे चक्कर मारो। ए बेटा हाँ तो पड़े रहे ऐसे ही। एकदन्तश्च कपिलो गजकण्ठालम्बोदरश्च विघ्नाशो विनायकः धूम्रकेतुगणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि पठेत् सूर्याभि मापते स्वाहा इदम् अर्यमणे नमः। ॐ इयं नार्योपदेश राजापन्थिका आयुष्मानस्तु मे पतिर्धन्तां ज्ञातुं स्वाहा इदम् अग्नये नमः। ॐ इमां राजानावां काम्यग्नौ समृद्धिकरणं तव मम तुभ्यं च श्रवणनं तदग्निमेवं स्वाहा इदमग्नये नमः। जैसे साथ दिए हुए बड़े यहाँ ओम सर्व मंगल मंगले शिवे सर्वार्थ साधिके। चलो सब छोड़ देना है। नागाय नमः। अब आप आ जाओ। एक और बस सब नहीं बनो चलो छू के रखो आराम से। रखे रहो आराम से रहो बस। मैं नीचे लो। हाथे से आधे ठेला से सीधा सीधे चलाओ चलाओ। ओम एक विषय विश्वत्वम नयतोम ओम द्विजय विश्वत्वम नयतोम त्रिनिदाय कोखाय विश्वत्वम नयतोम पंचमसोभ्यो विश्वत्वम नयतोम ओम सतद्रव्यो विश्वत्वम नयतोम ओम सप्तमे ओम सखे सप्ताभो विश्वत्वम नयतो। चलो अपने स्नान अपने अपने बैठने के लिए कन्या की शर्तें हैं जो कि वर मान मतलब मान लेता है तो कन्या जो है बाएं भाग में आएगी। हमारी कन्या पहला वचन कह रही है कि तीर्थ व्रत उद्यापन कि आप कोई भी तीर्थ करने जाएं, कोई व्रत करें, व्रत का उद्यापन करें, कोई यज्ञ करें या दान संबंधी काम करें और इन सब कामों में आप मुझे भी साथ रखना स्वीकार करें, मुझे भी साथ लें तो मैं आपके बाएं भाग में आने के लिए तैयार हूँ। दूसरी शर्त है कन्या की अव्य प्रदानैर्मरान् पितृं च कव्य प्रदानैर्यदि पूजेथा वामांग मायामि तदा त्वदीयं जगाद कन्या वचनम द्वितीयम। कन्या दूसरा वचन कह रही है कि हव्य प्रदान मरान पितृं च कि अमर कहते हैं देवताओं को कि यदि आप देवताओं का हवन वगैरह करें, पूजन पाठ करें और कव्य प्रदान पूजे था और पितरों का पिंडदान करें। कव्य माने पिंडदान और मतलब जैसे देवताओं का पूजन कर रहे हैं उसमें भी, पिंडदान में भी, ये सभी कार्यों में आप मुझे भी साथ रखना स्वीकार करें तो मैं आपके बाएं भाग में आने के लिए तैयार हूँ। मानव को सबकी जिम्मेदारी मेरे ऊपर छोड़ें तो मैं आपके बाएं भाग में आने के लिए तैयार हूँ। कमाई खर्चा करिए, धन धान्य हो रहा है उसको संभाल के रखें। भर्तिका पहले आपको प्रोषित भर्तिका बनना पड़ेगा। कह प्रोषित भर्तिका कहते किसको हैं? कह क्रीड़ा शरीर संस्कार समाजोत्सव दर्शनम। जब मैं घर पे रहूँ तुम क्रीड़ा करो, सजो सवरो, हंसी मजाक आदि सब कार्य करो। जब मैं घर पे न रहूँ तुम इन सब चीज़ों से मुंह मोड़ लेना। और वर दूसरे वाक्य में कह रहा है विष्णु वैश्वानरः साक्षी ब्राह्मणा ज्ञाति बांधवः पंचमं ध्रुवमालोक्य साक्षी त्वं ममागता। वर कह रहा है कि पांच लोगों को साक्षी मानते हुए मैं तुम्हें अपने पत्नी स्वरूप स्वीकार कर रहा हूँ। कहे पांच लोग कौन कौन साक्षी हैं? कहे विष्णु वैश्वानर साक्षी, भगवान विष्णु साक्षी हैं क्योंकि कलश में कलशस्य मुखे विष्णु, कलश में सर्वदा देयम हृदयम स्वरानने, हे वरानने हे प्रिय, यह जो मैंने आपसे बात कही है इसको तुम हमेशा अपने हृदय में याद करके रखना। ये नहीं कि यहाँ मैं कह रहा हूँ फिर भूल जाओ, ऐसा नहीं, इसको याद करके रखना। वर चौथे वाक्य में कह रहा है मम तुष्टिश्च कर्तव्य बंधो नाम भक्तिमादरात् मम आज्ञया परिपाल्यैषा पातिव्रत परायणे। है कि मम तुष्टिश्च कर्तव्य, जिस प्रकार से हमें संतुष्टि हो तुम्हें वही कार्य करना चाहिए और वही कार्य करना होगा। मम तुष्टिश्च कर्तव्य बंधु नाम भक्ति मादरात, हमारे बंधु बांधव, चाचा, माता पिता, भाई बहन सबका आदर भाव करना होगा। नियम भी है, वैसे भी है कि बड़े लोगों का आदर भाव संस्कार करना चाहिए और हमारा शास्त्र भी कहता है बंधु बांधव का आदर भाव संस्कार। कहाँ बेच रहे हो तो वर महोदय जी, हाँ क्या हानि हो रही, सब कुछ आपने कहा था कैसा देंगे, तो वर भी कहें ठीक है। बिना पत्नी कथम धर्म आश्रमाणाम प्रवर्तते, यह जो गृहस्थ आश्रम है बिना पत्नी का संभव नहीं है, लेकिन पहले तुम विश्वास पात्र तो बनो, उस लायक तो बनो कि मैं तुम्हारे सब विश्वास करूं। मान लिए मैं कमा के लाया तुम्हें दे दिया, तुम ले जाकर सब ब्यूटी पार्लर में उड़ा डाली, यहाँ घर वाले सब परेशान, घंटे घंटे ब्यूटी पार्लर जाओ, भगवान ऐसा करता है। अब गम है, महीने में जाएंगे नहीं जाएंगे। तो जिस प्रकार से जो कार्य करना चाहिए, जो कि सब परिवार एकत्रित होकर के चले, ये सब स्वीकार है। कहते हैं कि ये जो ये तात्पर्य देता विवाह, इसीलिए तोता गाड़ा जाता है, नहीं तो लोग कौवा भी बना कर काट सकते थे। कह नहीं, तोता कितना भी तीखा खाता है लेकिन वो बोलता मीठा ही है। बांस के क्लेशानन्तरं ध्रुवं पश्यति वधूः। ॐ ध्रुवमसि ध्रुवं वा पश्यामि ध्रुवो वैशे पोषे महे मह्यं त्वा अदाता बृहस्पतिर्मया पत्या। फोटो ले लिया, फोटो हो जाए तो करवा उतार। यथास्थं विपरीतनौ मंगलं भगवान विष्णु मंगलं गरुडध्वज मंगलं पुंडरीकाक्ष मंगलायतनो। हेलो हाथ में हृदय लंबा करावा, हाथ में चलो ऐसे दिखावा, दीपक दिखाई दे, चलो हृदय, हाँ दाहिना हाथ ऐसे हृदय में लगाऊंगी। व्रते मम व्रते मे हृदय दधामि मम चित्तं मनुचित्तं मे दधास्तु मम वाचा मे गमनजसस्त्वां प्रजापतिस्वानियुक्तं मह्यं प्राध्वनेशो गणाशो पातप्रमयः पतयन्ति जहवाः कृतधारा अर्घो न वाजे काष्ठान्वेन्तर्नद्वेपिन्वमानः। ॐ सिन्दूरं शोभनं रक्तं सौभाग्यं। ये सामने देख लीजिए, सामने देख लीजिए। हाँ उसको सही कर दीजिए पीछे। केदार पंपा सुरनैमिषारण्यं कुर्वन्तु वः पूर्णमसितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भसहितो हुतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। सफला सन्तु पूर्णा सन्तु मनोरथा शत्रूणां बुद्धिनाशो मित्राणां च। अक्षय दे दें भैया, 10 रुपये शोपूर्ण फल प्राप्ति गावां गोत्र भारद्वाज गोत्रोत्पन्नः अमित कहिए शर्मा सपत्नी सहित पहली बार अब सपत्नी का आप पूजन करने जा रहे हैं। इधर देखो हाँ क्या भैया, हाँ हाँ इसीलिए सपत्नी पाला पूजन। ओम हरि ओम जाग्रत दूरमुदयति दैवान्तदुसुप्तस्य तथैवैति दूराङ्गमं ज्योतिघां ज्योतिरेकन्तन मे मनः शिवसङ्कल्पमस्तु। ओम नमो गणेभ्यो गणपतिभ्यो नमो नमो भ्रातृभ्यो ओम दधिघ्राणो आकाशवाजनः सुरभिनो मुखाकृपण आयुगं हितारिखत। बेटा पाँच दूरे प्राध्वनेशो गणाशो वातप्रमयः। वदन्ति हवाह वाजे राष्ट्रान्वेन्तान् पिन्वमानः। जो हाथ में लगा हुआ है गौर को पूजन किया। कामार्थ सिद्ध्यर्थं पुनः पुनरागमनाय जाव लक्ष्मण नारायण भगवान की जय। बोलो सियावर रामचंद्र की जय, बोलो लक्ष्मी नारायण भगवान की जय, आशीर्वाद। बोलो वृंदावन बिहारी लाल की जय, हर हर महादेव। हर हर महादेव की जय। लावा देवाजी। हाँ? लावा देवाजी। हाँ। और ये आशीर्वाद। अचल रहे अहिवात तुम्हारा, सुन सिय सत्य असीस हमारी, पूजहि तुम्हारी। मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलाय नमो हरि। बोलो सियावर रामचंद्र की जय। बोलो कृष्ण कन्हैया लाल की जय। बोलो बांके बिहारी लाल की जय। ओम नमः पार्वती पतये हर हर महादेव। पंडित जी एक चुनरी हे द्यायचं ना, द्यायचं आपण द्यायचं। लेकिन तो उधर लड़का से मिलेला। एक बार इधर देख लीजिए आंटी, थोड़ा एक सेकंड ये सामने देख लीजिए एक बार। थैली डाल रहा है उसके अंदर आगे उसको उठा लो वहाँ से। उनको जरा इधर, हाँ। अभिलाष का दबाना को देव कला। इधर देखिए, इधर देखिए दोनों जन। जरा आप इधर देखिए। तो सुन ए आकाश, अरे कृष्णा इधर आओ। इधर देखिए। Thank you. जरा आप भी फेस ऊपर करो भाई। बराबर है। ये बड़ी सड़क छोटी नहीं। इधर देखिए, इधर। बासमती के चावल ना खाइए तो हां हे तनी टेबल में ना उठा ले चावल ना उठा दे दे थरिया लोटा लेके गायब। ऋतिक वो नाव ना ओके बोल देना थरिया लेके चला ना। ए गणेश यहाँ गणेश यहाँ कन्यादान पर एक ही बर्तन मंगा। एक ही शादी एक ही बार होगी, एक ही बार देना है, 10 बार थोड़ी करोगे। नुकसान क्या चाहिए देंगे अपने आप। नुकसान हो गया तुम्हारा, तुमने वीडियो नहीं देखा था मेरा वाला? अरे एकदम नुकसान हो गया अभी। अब डिमांड भी नहीं कर सकते, जो मिलेगा वो ले लेना अभी चुपचाप से। पैकेट वो येलो इसमें है, ग्रे वाले में। इधर ग्रे ग्रे 5 बार किलो देखने की जरूरत नहीं, पूरा खत्म करना है। हाँ जल्दी हटो एक मिनट। ये पीछे ये रखा है ना पगड़ी, वो यूज करनी है, दे दो। हाँ ये ले लो, ये बड़ा वाला टिश्यू है। चलो आंटी। कहाँ आंटी को लेके जा रहे हो अभी? जो तो पैसा है ना, ले लेंगे। जी पे कर देंगे, जी पे कर देंगे, उनमें घोटाला हो जाएगा। इन लोग को मना लेगा। हमें पानी पिला। तेरा ले लिया, सब ले लिया ना? पूरा पूरा अंदर तक जाना चाहिए। रुको चलो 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 रुको यार, कैमरा आपका आगे आ गया। आप भी पिला दो। हाथ में देंगे तो लेंगे नहीं। बोलो फोन जब्त हो गया है। मान रखो जरा। मार सकते तो मार दीजिए। सबका पकड़ के रखो। भाभी थोड़ा सर हटा दीजिए। हाँ हमें थोड़ा सा पीछे दे। ए आशीष पानी दो, पानी एक ग्लास में पानी दो। ग्लास में नहीं तो बॉटल देखो, इधर देखो, इधर देखो दोनों। सामने देखिए। Thank you. देख लेती हूँ। नहीं थैली वाली सब लेके आए, पर्स लेके आए, पर्स लेके आए। दो गाड़ी मुझे खत्म हो गया वो, खत्म। चलो कितने बड़े एक काम करो, मुझे और गाड़ी जितनी होगी तो मैं आता हूँ। गाड़ी फुल हो रहा जाओ नीचे आओ, नीचे। आवत है लड़की साथ बैठी, साथ लड़की बैठी, अब बाद में जाएगी फिर कहाँ बैठेगी वो बोल रहा हूँ, तू वहाँ बैठ जाएगी।